नमः श्री महागणाधिपतये नमः श्री महालक्ष्मी सरस्वत्यै नमः श्रीमात्रे नमः हरि ओम ओम देवीं वाचमजनयन्त देवास्तां स्वरूपाः पशो वदन्ते स्थानो मन्त्रेशमुच्चन्दहाराद्धेनुर्वागस्मानो वसस्तदयनो ओम यस्यो नामरूपाभ्यां या देवी सर्वमङ्गलाः त्रयोदशां स्मरणार्थां सर्वतो जयमङ्गलम् शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे तमेव रत्नं सन्तदेवा ताराबलं चन्द्रदेवा लक्ष्मीपते देवीं स्मरामि यत्र योगीश्वर कृष्णो यत्र पादो रुद्रः तत्र स्थितियोर्भवत्रिवाणी त्रिपत्रिमोहा स्मृते सकलकल्याणभागनिर्मितदेते पुरुषस्समयं नित्यं सर्वदा कार्येषु सर्वदा नास्ति देशो मङ्गलम् येषां वृत्तिस्तु भगवान् मङ्गलाय हरिलाभस्तेषां जयस्तेषां गतस्तेषां परमः येषाम् इति वरस्यामो हृदयस्थो जनार्दनः आपदापहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते ओम श्री लक्ष्मी नारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः श्रीब्रह्मदाभ्यां नमः अरुंधती वसिष्ठाभ्यां नमः श्री सीतारामभ्यां नमः श्री गौरीशंकरदेवताभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः ओम गणानान्त्वा गणपतिगुरुपमामहे कविं कवीनामुपमस्तवस्तमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पदां शृण्वन्नो दिविश्येदसादमयमहोत्तमोऽस्तु वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वदा कार्येषु सर्वदा श्रीमहागणाधिपतये नमः ओम महाजनाकेशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अदोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतविसाचां यते निर्भागाः एते शमविरोधिनो ब्रह्मकर्मसमारभे ओम भूहा ओम ओहा ओम महाः ओम जलः ओम तपः ओम सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपो ज्योतिरसो ब्रह्मा ब्रह्मवस्त्रम् उमोपात्तादुर्दक्षे द्वारा श्री परमेश्वरः मन्दिस्यः श्री परमेश्वरः प्रीत्यर्थं शुभाभ्यां शोभने मुहूर्ते श्री महाविष्णोराज्ञाय सा प्रवर्तमानस्यः अद्य ब्रह्मणः द्विरात्रे श्वेतवराह कल्पे वैवस्वतमन्तरे कलिगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे श्री गंगागौरी शंकर देवालये श्री पार्वती देवी देवालये श्री महागणपति देवालये श्री नागेंद्र स्वामी देवालये श्री हनुमत्समेतः सीतारामस्वामी देवालये आलय प्रांगण समस्त देवता ब्राह्मणः गुरुचरणः भगवत्सन्निधौ अस्मिन् वर्तमान व्यवहारिका स्वस्ति श्री चान्द्रवर्ण श्री विश्वावसुनाम संवत्सरे दक्षिणायने कार्तिक मासे शुक्लपक्षे शरद ऋतौ नवम व्यायाम वासनानां वासरः बृहस्पति वासरः शुभवासरे श्रवण नक्षत्रे शुभ नक्षत्रे प्रातःकाल समये शुभ समये शुभ एवं विशेष विशिष्टायां शुभ दिनौ श्रीमान् तिरुमलः गोत्रोद्भवस्यः रेवणीचल भक्तजन सकल गोत्रोद्भवस्यः नाना गोत्रोद्भवस्यः नानानामदेस्यः रेवणीचल ग्रामक्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्यादि अभिवृद्ध्यर्थं वृत्ति विद्या व्यापार वाणिज्य पशुसंपद व्यवसाय अभिवृद्धि सिद्ध्यर्थं धनधान्य समृद्ध्यर्थं धनकनक वस्तु वाहनादि अभिवृद्धि सिद्ध्यर्थः श्री गंगा गौरी शंकर देवता अनुग्रहार्थ सिद्ध्यर्थं गोत्रोद्भवस्यः नागळगोत्रोद्भवस्यः कर्मी महिधरनामदेस्यः पद्मजनामदेस्यः पृथ्वीनामदेस्यः माधवीनामदेस्यः सहकुटुम्बस्यः विरिसत्तगोत्रोद्भवस्यः पेण्डरकोटेश्वरनामदेस्यः बालत्रिपुरसुन्दरीनामदेस्यः सहकुटुम्बस्यः पणिविसरगोत्रोद्भवस्यः कलवसुब्बालनामदेस्यः विजयकृष्णनामदेस्यः चिरञ्जीव गणेशकुमारनामदेस्यः गौतमबाबुनामदेस्यः नागेश्वरनामदेस्यः नलिनीनामदेस्यः चिरञ्जीव अखिलासौजन्यनामदेस्यः गौतमीनामदेस्यः
गंगाधर नामदेशः अंकशेट्टी नामदेशः इंद्रावली नामदेशः आंजनेय नामदेशः शारदा नामदेशः मणिकंठ नामदेशः सहकुटुंबस्य पुट्नोळगोत्रस्य मौत्र वेंकटेश नामदेशः गंगम्म नामदेशः मल्लारेड्डी नामदेशः अन्नपूर्ण नामदेशः कोटिरेड्डी नामदेशः विजय नामदेशः कृष्णारेड्डी नामदेशः मंगादेवी नामदेशः श्रीनिवास रेड्डी नामदेशः पद्मावती नामदेशः चिरंजीव धीरज रेड्डी नामदेशः चिन्नमल्लारेड्डी नामदेशः सुनीता नामदेशः सोमुल पुल्लारेड्डी नामदेशः मल्लेश्वर नामदेशः काकुनूरी सुब्बारेड्डी नामदेशः विजयलक्ष्मी नामदेशः सहकुटुंबस्य सरगपुरगोत्रस्य तलवीटी वेंकटेश्वर नामदेशः लक्ष्मण नामदेशः मट्टय नामदेशः नागकृष्ण नामदेशः चिरंजीव राकेश नामदेशः राजेश्वर नामदेशः सुरेश कुमार नामदेशः सावित्री नामदेशः चिरंजीव स्नेहाश नामदेशः मलक नामदेशः सहकुटुंबस्य अडिगसरगोत्रस्य करवलक्ष्मण नामदेशः कृष्णकुमार नामदेशः जानकीराम नामदेशः दुर्गाभवानी नामदेशः चिरंजीव मानसलक्ष्मी नामदेशः शरण्य नामदेशः दुर्गेश नामदेशः वेंकट सुब्रह्मण्य नामदेशः कुसुमकुमार नामदेशः चिरंजीव मोहनीश नामदेशः निखिलेश नामदेशः सहकुटुंबस्य नूरेड गोत्रोत्सवस्य नूरेड नामरेड्डी नामदेशः ज्योति नामदेशः चैतन्य नामदेशः विष्णुवर्धन नामदेशः सहकुटुंबस्य एरिसट्ट गोत्रोत्सवस्य पेंडल वेंकटराव नामदेशः सुभरत्न नामदेशः श्रीनिवास नामदेशः सवती नामदेशः चिरंजीव पवित्र श्री लक्ष्मी गायत्री नामदेशः जयवीर नंदन नामदेशः सहकुटुंबस्य उडुतोळ गोत्रोत्सवस्य गोपिरेड्डी मल्लारेड्डी नामदेशः नागकृष्ण नामदेशः चिरंजीव वेंकट भार्गवरेड्डी नामदेशः सर्वाणि नामदेशः सहकुटुंबस्य आत्रेय गोत्रोत्सवस्य वेलगपुरी श्रीनिवास नामदेशः सुभारेड्डी नामदेशः मनोज कुमार नामदेशः यशवंत नामदेशः सहकुटुंबस्य बलिसट्ट गोत्रोत्सवस्य मट्ट वेंकटरत्न नामदेशः नरसिंहगुप्त नामदेशः श्रीश नामदेशः चिरंजीव साईराम नामदेशः साई काव्य नामदेशः सहकुटुंबस्य उपगोत्रोत्सवस्य चिरकर पट्टारेड्डी नामदेशः सावित्री नामदेशः वेंकट सुरेश नामदेशः वेंकट नरसिंह नामदेशः श्री वेंकटरमण फर्टिलाइजर्स ग्रुप ऑफ इंडस्ट्रीज व्यापार नामदेशः सहकुटुंबस्य बसरेड्डी गोत्रोत्सवस्य इंदूर तिरुपतिरेड्डी नामदेशः नागेंद्र नामदेशः प्रशांत रेड्डी नामदेशः पद्मावती नामदेशः चिरंजीव दीक्षित रेड्डी नामदेशः सहकुटुंबस्य पडेगिसड गोत्रोत्सवस्य करवल कांकुडेश्वर नामदेशः मंगम नामदेशः मणिकंठ नामदेशः ऊहा नामदेशः चिरंजीव केसरी नामदेशः गीतिका श्री नामदेशः श्री लक्ष्मी रामांजनेय ब्रोकर्स व्यापार नामदेशः वेंकट हनुमान काटन ट्रेडर्स व्यापार नामदेशः सहकुटुंबस्य निरकाल गोत्रोत्सवस्य देवर सत्रण नामदेशः सुब्बम नामदेशः वीर वेंकट नागरप्ಪ नामदेशः गौतमी नामदेशः सहकुटुंबस्य श्रीशट्ट गोत्रोत्सवस्य मोडपुत्र ईश्वरी नामदेशः वेंकट नारायण नामदेशः नागवली नामदेशः चंद्रपद्मविष्णु नामदेशः लोकेश गुप्त नामदेशः सहकुटुंबस्य सूर्यग्रह गोत्रोत्सवस्य कालकी राज्यलक्ष्मी नामदेशः सुरेश कुमार नामदेशः लक्ष्मी कल्याणी नामदेशः चिरंजीव नागलक्ष्मी नामदेशः नागचैतन्य नामदेशः सहकुटुंबस्य निरोल गोत्रोत्सवस्य अनाद्रि चंद्रगिरि नामदेशः वेंकट लक्ष्मण नामदेशः राम सुब्बारेड्डी नामदेशः लक्ष्मी सुंदर नामदेशः चिरंजीव गगन नामदेशः सहकुटुंबस्य मल्लेपुर गोत्रोत्सवस्य मंडी कोट नामदेशः रमण नामदेशः अंजी नामदेशः वेंकटेश्वर नामदेशः सहकुटुंबस्य पट्टेल गोत्रोत्सवस्य कटार श्री नामदेशः नागेंद्र नामदेशः चिरंजीव धनुष नामदेशः सहकुटुंबस्य नक्षत्र गोत्रोत्सवस्य उलिरेड्डी वेंकटेश्वर नामदेशः लिंगम नामदेशः महेश नामदेशः रम्या नामदेशः चिरंजीव रोहित नामदेशः अमित नामदेशः रमेश नामदेशः काव्य नामदेशः चिरंजीव ऋषिवर्धन नामदेशः भौक्षित साई नामदेशः सहकुटुंबस्य कोनाल गोत्रोत्सवस्य येलुगुनि भूलक्ष्मी नामदेशः वेंकट मोहन कृष्ण नामदेशः भवानी नामदेशः येलुगुनि नरसिंह नामदेशः सहकुटुंबस्य मेघावत बालकृष्ण नायक नामदेशः लक्ष्मीभाई नामदेशः चिरंजीव लीलाकिरण नायक नामदेशः सुमति भाई नामदेशः मेघावत दावीर नायक नामदेशः लक्ष्मी भाई नामदेशः सहकुटुंबस्य केलावत गोत्रोत्सवस्य गोडावत बथुर नायक नामदेशः सोगी भाई नामदेशः मधु नायक नामदेशः सहकुटुंबस्य पमार गोत्रोत्सवस्य जलतला सीता भाई नामदेशः श्रीनिवास नायक नामदेशः जय भाई नामदेशः सोमशेखर नायक नामदेशः कार्तिक नायक नामदेशः सहकुटुंबस्य रेचल गोत्रोत्सवस्य सिद्धिपल्ली वेंकट लोकेश नामदेशः सत्यवती नामदेशः लक्ष्मी शर्मा नामदेशः ललिता श्रीहरि नामदेशः सहकुटुंबस्य अलगिचंद गोत्रोत्सवस्य प्रथमली कृष्णमोहन नामदेशः लक्ष्मी नामदेशः प्रेम सागर नामदेशः चरवतराव नामदेशः लक्ष्मण नामदेशः सहकुटुंबस्य इरिसट्ट गोत्रोत्सवस्य श्री महालक्ष्मी मर्चेंट व्यापार नामदेशः पेंडल वेंकटराव नामदेशः रत्नावली नामदेशः चिरंजीव साई वेंकट नामदेशः हारिका नामदेशः सहकुटुंबस्य इडिगोडी गोत्रोत्सवस्य ताडिगदेश सुब्बाराव नामदेशः कोडेश्वर नामदेशः नागांजनेय नामदेशः नागकृष्ण नामदेशः चिरंजीव यशवंत चंद्र नामदेशः सहकुटुंबस्य
अमारगोत्रोद्भवस्य वरदावत बद्दुनायक नामदेशः चरकाभाई नामदेशः श्रीनायक नामदेशः भागीभाई नामदेशः ब्रह्मम नायक नामदेशः पद्मश्री भाई नामदेशः चिरंजीव शिवप्रभुभाई नामदेशः अश्विनाभाई नामदेशः महेश नायक नामदेशः सगरंबस्य गंगावतोत्रोद्भवस्य भूक्या चक्रभाग्य नायक नामदेशः लक्ष्मीभाई नामदेशः चिरंजीव भाग्यनायक नामदेशः आंजनेय नायक नामदेशः सगरंबस्य अमारगोत्रोद्भवस्य जबरा गोविंद नायक नामदेशः लक्ष्मीभाई नामदेशः सुरेश नायक नामदेशः अनिल भाई नामदेशः हर्षवर्धन नायक नामदेशः प्रवीण नायक नामदेशः कृष्णा नायक नामदेशः सगरंबस्य नक्षत्र गोत्रोद्भवस्य दुर्गति सत्य नामदेशः सोमम नामदेशः नायक नामदेशः अंजम नामदेशः चिरंजीव श्रीनिवास नामदेशः श्रीलेख नामदेशः पूजित नामदेशः सगरंबस्य बुद्धराज गोत्रोद्भवस्य वैशंकर रघुनाथ नामदेशः वेंकट नामदेशः चिरंजीव वशिष्ठ नामदेशः वेंकट साईनाथ नामदेशः पूजश्री वेंकट साई स्टील्स व्यापार नामदेशः सगरंबस्य नवगौड़ गोत्रोद्भवस्य पारणी चतुष्टाणी नामदेशः अंजम नामदेशः अंजरेड्डी नामदेशः अनंतरेड्डी नामदेशः वेंकट नामरेड्डी नामदेशः सगरंबस्य श्रीशक्र गोत्रोद्भवस्य मोडगोत्र वेंकट सुब्बम्म नामदेशः मोडगोत्र वेंकट कोडेश्वर नामदेशः वेंकट रमादेवी नामदेशः चिरंजीव सौम्य गायत्री नामदेशः हर्ष सुविता नामदेशः गायत्री आइट्स व्यापार नामदेशः सगरंबस्य चीमन गोत्रोद्भवस्य भूक्या हरिनायक नामदेशः लक्ष्मीभाई नामदेशः चिरंजीव वीर शिवा मल्लेश नामदेशः जयश्रीभाई नामदेशः सगरंबस्य मत्स्य गोत्रोद्भवस्य नेनावत रामबाबु नायक नामदेशः कोडेश्वरीभाई नामदेशः चिरंजीव गोवर्धन नायक नामदेशः निरंजन नायक नामदेशः रामचरण नायक नामदेशः सगरंबस्य परमगौड़ गोत्रोद्भवस्य भागिनी नायक नामदेशः मल्लेश नामदेशः रामांजलि नामदेशः मौलिका नामदेशः निधीश नामदेशः प्रज्ञश्री नामदेशः शिवारेड्डी नामदेशः भागिनी मल्लारेड्डी नामदेशः भौतर कोटम नामदेशः सगरंबस्य वशिष्ठ गोत्रोद्भवस्य कुलवर शिवराम नामदेशः हनुमाय नामदेशः गोपाल कृष्णबुद्ध नामदेशः सुवर्ण संजय नामदेशः गोपाल राव नामदेशः हनुमत कुमार नामदेशः वेंकट सुरेश कुमार नामदेशः श्रीश नामदेशः चिरंजीव अनिरुद्ध नामदेशः वरलक्ष्मी हेमय नामदेशः मधुरी नामदेशः सहगणपस्य आत्रेय गोत्रोद्भवस्य गोत्रभाग महालक्ष्मी नामदेशः वेंकट नाग गोपालकृष्ण नामदेशः राजेश नामदेशः श्रीहर्ष नामदेशः आदित्य नामदेशः सगरंबस्य नाना गोत्रोद्भवस्य भूचर साम्राज्य नामदेशः नरसिंहारेड्डी नामदेशः चंद्रकला नामदेशः रामचंद्रारेड्डी नामदेशः प्रणति नामदेशः चंद्रशेखर नामदेशः वसंत नामदेशः सगरंबस्य बलिशंकर गोत्रोद्भवस्य मंडप वेंकटरत्न नामदेशः नरसिंह नामदेशः लक्ष्मी नामदेशः चिरंजीव दिव्या नामदेशः रम्या नामदेशः लावण्य नामदेशः सगरंबस्य परमगौड़ गोत्रोद्भवस्य भागिनी कनकरेड्डी नामदेशः असूर्य नामदेशः शैलारेड्डी नामदेशः भव्य नामदेशः सगरंबस्य गोवर गोत्रोद्भवस्य पोलु सुब्बारेड्डी नामदेशः विजयलक्ष्मी नामदेशः चिरंजीव वेंकट साई हर्षित नामदेशः वेंकट साई पंडित नामदेशः सगरंबस्य रामाजी गोत्रोद्भवस्य वैर श्रीनिवास नामदेशः श्रीलंका नामदेशः चिरंजीव वैष्णव नामदेशः अमित कुमार नामदेशः मुन्नम नामदेशः सगरंबस्य उल्ला गोत्रोद्भवस्य औल गणेश नामदेशः गोविंद नामदेशः नायक नामदेशः रजनी नामदेशः चिरंजीव गौतम नामदेशः देवाकर नामदेशः सगरंबस्य नक्षत्र गोत्रोद्भवस्य दुर्गिणी वेंकय नामदेशः श्रीनिवास नामदेशः अनुराधा नामदेशः चिरंजीव नागेश्वर नामदेशः निखिलेश नामदेशः सगरंबस्य नक्षत्र गोत्रोद्भवस्य दुर्गिणी वेंकटेश्वर नामदेशः श्रीश नामदेशः चिरंजीव लास्य नामदेशः पल्लवी नामदेशः गुरुगुरु नामदेशः अनंतोत्तम नामदेशः सगरंबस्य मस्त्रेड गोत्रोद्भवस्य येस्मिन अमरे नामदेशः अंजम नामदेशः अनुषा नामदेशः मणिकंठ नामदेशः सहगरंबस्य मस्त्रेड गोत्रोद्भवस्य वत्सा वेंकटेश्वर नामदेशः भयम नामदेशः वेणुगोपाल नामदेशः दंडय नामदेशः भुवनेश्वर नामदेशः नागेंद्र बाबू नामदेशः सगरंबस्य नेपाल गोत्रोद्भवस्य उलुगुडी अशोक रेड्डी नामदेशः लक्ष्मी नामदेशः चिरंजीव नागग्रीश्वरेड्डी नामदेशः देवी सहस्ररेड्डी नामदेशः सगरंबस्य मच्छरड गोत्रोद्भवस्य चंद्र बोधराज नामदेशः वेंकट नामदेशः नागज्योति नामदेशः सगरंबस्य मार्केटय गोत्रोद्भवस्य कोल्ली वेंकटेश्वर नामदेशः मणिलक्ष्मी नामदेशः शिवकुमार नामदेशः गोवली कीर्ति नामदेशः सगरंबस्य विपत्त गोत्रोद्भवस्य येपुरी कृष्णमोहन नामदेशः येपुरी सुरेश नामदेशः सगरंबस्य मस्त्रेड गोत्रोद्भवस्य तिरुमलगुडी सुब्बाराव नामदेशः गुरुवप्प नामदेशः कौटम्म नामदेशः सगरंबस्य जरडेल गोत्रोद्भवस्य उज्ज्वल नामदेशः बालकम्म नामदेशः अर्जुन नामदेशः अशोक वर्धन नामदेशः सगरंबस्य नक्षत्र गोत्रोद्भवस्य भूमिनि वेंकटेश्वर नामदेशः भूलक्ष्मी नामदेशः अखिल नामदेशः यशवंत नामदेशः अर्जुन नामदेशः सगरंबस्य
श्यामलगुडिगोत्रोद्भवस्यः भट्टारु सुब्बय्यनामधेयस्यः गोविन्दनामधेयस्यः साईबाबानामधेयस्यः मल्लिकानामधेयस्यः राजुनामधेयस्यः प्रियांकनामधेयस्यः सगरपस्यः उल्लोटगोत्रोद्भवस्यः मुक्कु श्रीनिवासरेड्डिनामधेयस्यः पद्मनामधेयस्यः वेंकटचन्द्रशेखररेड्डिनामधेयस्यः सगरपस्यः उपराळगोत्रोद्भवस्यः श्यामलादिरेड्डिनामधेयस्यः कुमारनामधेयस्यः वेंकटेश्वरेड्डिनामधेयस्यः पार्वतीनामधेयस्यः चिरञ्जीवलीलावतीनामधेयस्यः तम्बिदनामधेयस्यः नागिरेड्डिनामधेयस्यः नागमल्लेशनामधेयस्यः नर्सिरेड्डिनामधेयस्यः सगरपस्यः पस्रेडगोत्रोद्भवस्यः तिरुवलुगुडिरायनामधेयस्यः कोडेश्वरनामधेयस्यः कोट्टयनामधेयस्यः रेणुकानामधेयस्यः चिरञ्जीवल्लेशनामधेयस्यः प्रणीतनामधेयस्यः सगरपस्यः कोट्टयनामधेयस्यः वेंकटनागमल्लेशनामधेयस्यः सगरपस्यः विजयगोत्रोद्भवस्यः तरगोत्र अंकाळनामधेयस्यः अन्यमनामधेयस्यः श्रीनुनामधेयस्यः सुभाषनामधेयस्यः चिरञ्जीव वेंकटेश्वरनामधेयस्यः श्रीलक्ष्मीवैष्णवीदेवीनामधेयस्यः नागश्रीरामकृष्णनामधेयस्यः सगरपस्यः परमगौरगोत्रोद्भवस्यः बालिनारायणनामधेयस्यः राजेश्वरनामधेयस्यः ब्रह्मारेड्डिनामधेयस्यः कल्पनामधेयस्यः चिरञ्जीव वेदसंहितारेड्डिनामधेयस्यः धरणिरेड्डिनामधेयस्यः विष्णुभद्ररेड्डिनामधेयस्यः ईश्वरेड्डिनामधेयस्यः सगरपस्यः गुरुद्रोळगोत्रोद्भवस्यः गोपिरेड्डि रमणारेड्डिनामधेयस्यः अंजमनामधेयस्यः नागिरेड्डिनामधेयस्यः वीरनारायणरेड्डिनामधेयस्यः रेणुकानामधेयस्यः वरुणारेड्डिनामधेयस्यः तुलसीनामधेयस्यः सगरपस्यः मृगालगोत्रोद्भवस्यः पल्लरमणामधेयस्यः किरणकुमारेड्डिनामधेयस्यः वादेवीनामधेयस्यः रोक्षितरेड्डिनामधेयस्यः निवेदिकारेड्डिनामधेयस्यः सगरपस्यः मृगालगोत्रोद्भवस्यः पल्ल अंजलिरेड्डिनामधेयस्यः सौजन्यनामधेयस्यः चिरञ्जीव वेंकटादित्यकुमारेड्डिनामधेयस्यः वेंकटवर्तिकरेड्डिनामधेयस्यः सगरपस्यः परमगौरगोत्रोद्भवस्यः बालिमन्दिरेड्डिनामधेयस्यः मन्यमनामधेयस्यः माधवरेड्डिनामधेयस्यः सगरपस्यः ऐडिमलिगोत्रोद्भवस्यः रुद्रसत्यभामनामधेयस्यः रामलक्ष्मणामधेयस्यः चिरञ्जीव सत्यनामधेयस्यः पवननामधेयस्यः वेंकटनामधेयस्यः सगरपस्यः जरणिलगोत्रोद्भवस्यः तिरुवलुगुडिकोट्टमनामधेयस्यः रजतगोत्रोद्भवस्यः पालि सुब्बारावनामधेयस्यः लक्ष्मीकाव्यनामधेयस्यः कार्तिकनामधेयस्यः मुरारि माधुरीनामधेयस्यः सगरपस्यः मृगालगोत्रोद्भवस्यः पल्ले गोविन्दरेड्डिनामधेयस्यः विजयलक्ष्मीनामधेयस्यः नरसिंहारेड्डिनामधेयस्यः समर्थनामधेयस्यः लावण्यनामधेयस्यः कोटिरेड्डिनामधेयस्यः नीलिवानामधेयस्यः नागिरेड्डिनामधेयस्यः प्रवीरनामधेयस्यः रंगनायकरेड्डिनामधेयस्यः रमेशश्रीनामधेयस्यः भव्यश्रीनामधेयस्यः सगरपस्यः विभुवरगोत्रोद्भवस्यः चिरकलक्ष्मारेड्डिनामधेयस्यः कोडेश्वरनामधेयस्यः नागार्जुनरेड्डिनामधेयस्यः सगरपस्यः उदिराटगोत्रोद्भवस्यः कैवारेड्डिनामधेयस्यः सगरपस्यः नागरगोत्रोद्भवस्यः कन्नूरु नागिरेड्डिनामधेयस्यः लक्ष्मणनामधेयस्यः राजमोहनरेड्डिनामधेयस्यः सगरपस्यः आर्यगोत्रोद्भवस्यः अन्नरामकृष्णरेड्डिनामधेयस्यः मौलिकनामधेयस्यः जस्मितनामधेयस्यः सुधाकरेड्डिनामधेयस्यः जयलक्ष्मीनामधेयस्यः सगरपस्यः विजयगोत्रोद्भवस्यः वेंकटकोटेनामधेयस्यः मंगमनामधेयस्यः वीरांजनेयनामधेयस्यः भूलक्ष्मीनामधेयस्यः चिरञ्जीव मुरारिनामधेयस्यः आद्यनामधेयस्यः मल्लिकार्जुननामधेयस्यः सगरपस्यः पौचकगोत्रोद्भवस्यः पौरुलिपुलानामधेयस्यः नागलक्ष्मीनामधेयस्यः चन्द्रशेखरनामधेयस्यः अनुप्रियांकनामधेयस्यः चिरञ्जीव अभिनन्दशम्भुनामधेयस्यः वेंकटपवनकुमारनामधेयस्यः सुकन्यानामधेयस्यः सगरपस्यः विदर्भगोत्रोद्भवस्यः वेंकटेश्वरनामधेयस्यः वेंकटबाबुनामधेयस्यः राजेशनामधेयस्यः सगरपस्यः विदर्भगोत्रोद्भवस्यः धरणी वेंकटमल्लिकार्जुननामधेयस्यः विजयलक्ष्मीनामधेयस्यः वेंकटगुरुनाथनामधेयस्यः राधिकानामधेयस्यः सगरपस्यः नाभिलगोत्रोद्भवस्यः बल्सुरि कोडेश्वरनामधेयस्यः नागलक्ष्मीनामधेयस्यः सरळानामधेयस्यः कौसल्यनामधेयस्यः प्रवीणनामधेयस्यः वेंकटनामधेयस्यः सगरपस्यः गन्धोडिगोत्रोद्भवस्यः कोङ्कालक्ष्मीनामधेयस्यः कोङ्का वेंकटेश्वरनामधेयस्यः रमणानामधेयस्यः चिरञ्जीव भवानीनामधेयस्यः त्रिलोकेश्वरीनामधेयस्यः वैष्णवीनामधेयस्यः सगरपस्यः गन्धोडिगोत्रोद्भवस्यः कोङ्का रामारावनामधेयस्यः आदिलक्ष्मीनामधेयस्यः चिरञ्जीव विनयनामधेयस्यः आराध्यनामधेयस्यः सगरपस्यः चिरामलगोत्रोद्भवस्यः सोमरत्नचन्द्रारेड्डिनामधेयस्यः पवित्ररेड्डिनामधेयस्यः शान्तिप्रियनामधेयस्यः वेंकटनागकृष्णनामधेयस्यः महेश्वरीनामधेयस्यः सगरपस्यः निगडगोत्रोद्भवस्यः नगिरिश्रीनामधेयस्यः लक्ष्मणनामधेयस्यः नागपवननामधेयस्यः सगरपस्यः दुर्गावद्गोत्रोद्भवस्यः भूक्यरामुनायकनामधेयस्यः जिन्नाभाईनामधेयस्यः चिरञ्जीव श्रीरामनायकनामधेयस्यः साईरेखाभाईनामधेयस्यः सगरपस्यः अक्षत्रगोत्रोद्भवस्यः उर्गिनागैनामधेयस्यः पौलनामधेयस्यः सतीशनामधेयस्यः अशोकनामधेयस्यः सगरपस्यः सगरगोत्रोद्भवस्यः चित्ता श्रीनिवासरेड्डिनामधेयस्यः नागवरीनामधेयस्यः चिरञ्जीव राजशेखररेड्डिनामधेयस्यः करुणाकरेड्डिनामधेयस्यः सगरपस्यः आरगडगोत्रोद्भवस्यः अन्नकदवेरेड्डिनामधेयस्यः शिवलक्ष्मीनामधेयस्यः अमरलिंगारेड्डिनामधेयस्यः सुनीतानामधेयस्यः चिरञ्जीव अर्शिकानामधेयस्यः दीक्षितनामधेयस्यः अन्यम ईश्वरनामधेयस्यः सगरपस्यः
अमिडिकुलगोत्रोद्भवस्यः गंगिशेट्टी नासरत्ननामधेयस्यः नागरत्ननामधेयस्यः रामलिंगेश्वरनामधेयस्यः श्रीलक्ष्मीनामधेयस्यः चिरंजीव ऋत्विकानामधेयस्यः हरिहरनामधेयस्यः सकलंपस्यः श्रीरामगोत्रोद्भवस्यः सोमवल्लरेड्डिनामधेयस्यः प्रणमनामधेयस्यः गोपिरेड्डिनामधेयस्यः सकलंपस्यः नगुलगोत्रोद्भवस्यः वेंकटरेड्डिनामधेयस्यः सुजातनामधेयस्यः सर्वज्ञनामधेयस्यः चनकेश्वरनामधेयस्यः सकलंपस्यः पट्टणगोत्रोद्भवस्यः कटार जनकोटेश्वरनामधेयस्यः शैलपनामधेयस्यः नागराजनामधेयस्यः नागवल्लिकार्जुननामधेयस्यः सहगणपस्यः बलगोत्रोद्भवस्यः कुट्टारेड्डिनामधेयस्यः कुट्टारेड्डिनामधेयस्यः अक्कपनामधेयस्यः सहगणपस्यः पुलिगोट्टगोत्रोद्भवस्यः अखिलनामधेयस्यः चिरंजीव दुर्गामैत्रिरेड्डिनामधेयस्यः त्रिविक्रमरेड्डिनामधेयस्यः सकलंपस्यः गिरिवारगोत्रोद्भवस्यः वेंकट सुब्बारेड्डिनामधेयस्यः रामलपनामधेयस्यः सत्यनारायणरेड्डिनामधेयस्यः श्रावणनामधेयस्यः चिरंजीव हर्षवर्धनरेड्डिनामधेयस्यः कैवल्य अमृतवर्षनामधेयस्यः सकलंपस्यः श्रीरामगोत्रोद्भवस्यः सोमरपुल्लारेड्डिनामधेयस्यः पूर्णनामधेयस्यः प्रसन्ननामधेयस्यः सकलंपस्यः शेषम्मनामधेयस्यः सकलंपस्यः स्थानिकगोत्रोद्भवस्यः चाविडि वेंकटरामय्यनामधेयस्यः गंगमनामधेयस्यः वेंकटलक्ष्मीनामधेयस्यः नरसिंहनामधेयस्यः वेंकटेशनामधेयस्यः विजयराणीनामधेयस्यः हर्षवर्धननामधेयस्यः सहगणपस्यः पसुरेड्डिगोत्रोद्भवस्यः वत्सा वेंकटेशनामधेयस्यः सीतमनामधेयस्यः सहगणपस्यः नक्षत्रगोत्रोद्भवस्यः उदुर्विटि गोविन्दनामधेयस्यः वेंकटशेषनामधेयस्यः वेंकटप्रसादनामधेयस्यः भाग्यलक्ष्मीनामधेयस्यः मणिकुमारनामधेयस्यः सकलंपस्यः पापटगोत्रोद्भवस्यः गोकटि गोविन्दरेड्डिनामधेयस्यः अनितनामधेयस्यः चिरंजीव वेंकट सुरेन्द्ररेड्डिनामधेयस्यः सकलंपस्यः तांडुलगोत्रोद्भवस्यः काकल नारायणरेड्डिनामधेयस्यः रवादेवीनामधेयस्यः पाविरेड्डिनामधेयस्यः महेन्द्ररेड्डिनामधेयस्यः सकलंपस्यः उदगडगोत्रोद्भवस्यः सिद्धिनारायणरेड्डिनामधेयस्यः शरभनामधेयस्यः विजयवासरेड्डिनामधेयस्यः स्वातिनामधेयस्यः चिरंजीव अयश्रेड्डिनामधेयस्यः सकलंपस्यः परमगौडगोत्रोद्भवस्यः बारेड्डि नागिरेड्डिनामधेयस्यः कोडेश्वरनामधेयस्यः बीरारेड्डिनामधेयस्यः अनितनामधेयस्यः त्रिविक्रमरेड्डिनामधेयस्यः हर्षितरेड्डिनामधेयस्यः सकलंपस्यः कोनारगोत्रोद्भवस्यः बाल्किडि येडुगोंडनामधेयस्यः अन्यपनामधेयस्यः आञ्जनेयनामधेयस्यः भारतीनामधेयस्यः चिरंजीव अमूल्यनामधेयस्यः अनुनामधेयस्यः श्री नागमणिकण्ठनामधेयस्यः सकलंपस्यः पसुरेड्डिगोत्रोद्भवस्यः येस्वेन हनुमायपनामधेयस्यः नागराजनामधेयस्यः साईलक्ष्मीनामधेयस्यः चिरंजीव श्री हारिकानामधेयस्यः तेजस्वीनामधेयस्यः शिवयनामधेयस्यः सुब्रह्मण्यनामधेयस्यः चिरंजीव भार्गवकीर्तिनामधेयस्यः गौरवक्षयनामधेयस्यः सकलंपस्यः पुट्टाळगोत्रोद्भवस्यः मात्र नागेशरेड्डिनामधेयस्यः मंगमनामधेयस्यः सकलंपस्यः जनरगोत्रोद्भवस्यः अन्यपनामधेयस्यः इंदूरि वेंकटेशनामधेयस्यः रामजन्मनामधेयस्यः अशोकनामधेयस्यः सकलंपस्यः वीरवागोत्रोद्भवस्यः वेंकट रामसुब्बारेड्डिनामधेयस्यः विजयपनामधेयस्यः प्रवीणकुमारनामधेयस्यः पावनीनामधेयस्यः प्रवीणकुमारेड्डिनामधेयस्यः पावनीनामधेयस्यः चिरंजीव अविनाशरेड्डिनामधेयस्यः पंडितश्रीनामधेयस्यः सकलंपस्यः कोनारगोत्रोद्भवस्यः बालिरेड्डि बाबारावनामधेयस्यः अनुषानामधेयस्यः शैलजानामधेयस्यः गायत्रीनामधेयस्यः शिवमणिकण्ठनामधेयस्यः रमणानामधेयस्यः सकलंपस्यः जनरगोत्रोद्भवस्यः इंदूरि ब्रह्मण्यनामधेयस्यः श्रीलक्ष्मीनामधेयस्यः चिरंजीव श्रीशानामधेयस्यः श्रीरत्नामधेयस्यः कारुण्यनामधेयस्यः सिद्धैनामधेयस्यः श्रीलक्ष्मीनामधेयस्यः कोटप्पनामधेयस्यः सकलंपस्यः जनकवर्गोत्भवस्यः चरवाल जानैनामधेयस्यः शैलपनामधेयस्यः सैतानामधेयस्यः मीरावतीनामधेयस्यः चिरंजीव स्नावियनामधेयस्यः विनय कौशिकनामधेयस्यः सकलंपस्यः पसुरेड्डिगोत्रोद्भवस्यः तरुलगुडि श्रीनामधेयस्यः बुच्चपनामधेयस्यः मनकलेनामधेयस्यः अरुणानामधेयस्यः चिरंजीव शिवमणिनामधेयस्यः कृष्णानामधेयस्यः प्रेमचैतन्यनामधेयस्यः शेखरनामधेयस्यः पवित्रनामधेयस्यः चिरंजीव पूर्णानामधेयस्यः साईनामधेयस्यः संध्यानामधेयस्यः पिच्चपनामधेयस्यः सकलंपस्यः पाडावलगोत्रोद्भवस्यः कोट्टवेल श्रीनामधेयस्यः भूलक्ष्मीनामधेयस्यः वीरनागशिवानामधेयस्यः अनितानामधेयस्यः सकलंपस्यः नक्षत्रगोत्रोद्भवस्यः उर्विटि गंगुलनामधेयस्यः लक्ष्मीनरसिंहनामधेयस्यः बादरायनामधेयस्यः वेंकटरामनामधेयस्यः मणिकण्ठनामधेयस्यः ऐश्वर्यनामधेयस्यः सकलंपस्यः कर्मगोत्रोद्भवस्यः बालिरेड्डि कनकरेड्डिनामधेयस्यः कोटेश्वरनामधेयस्यः गुरुब्रह्मारेड्डिनामधेयस्यः सकलंपस्यः बीरावगोत्रोद्भवस्यः जनपद गोविन्दनायकनामधेयस्यः रामुलुभाईनामधेयस्यः बालाजीनायकनामधेयस्यः भाग्यनायकनामधेयस्यः केशरीभाईनामधेयस्यः सकलंपस्यः ताडिकोटगोत्रोद्भवस्यः तलसिल श्री रमेशबाबुनामधेयस्यः सुगतलक्ष्मीनामधेयस्यः सकलंपस्यः शिवगोत्रोद्भवस्यः वज्रसुन्दरारेड्डिनामधेयस्यः वरलक्ष्मीनामधेयस्यः सुधाकररेड्डिनामधेयस्यः श्रीलक्ष्मीनामधेयस्यः चिरंजीव विवेकरेड्डिनामधेयस्यः सकलंपस्यः शिवगोत्रोद्भवस्यः वज्राळ श्रीनिवासरेड्डिनामधेयस्यः नरनामधेयस्यः मिंडलनामधेयस्यः जगत् सूर्यरेड्डिनामधेयस्यः रवीन्द्ररेड्डिनामधेयस्यः चंद्रनामधेयस्यः यमुनारेड्डिनामधेयस्यः सकलंपस्यः मुद्राडगोत्रोद्भवस्यः पुट्टूरि चनकेश्वरनामधेयस्यः साई अमूल्यनामधेयस्यः
निष्ठारेड्डिनामदेशः दक्षिणरेड्डिनामदेशः आदिदक्षिणामदेशः सकलपस्यः श्रीरामगोत्रोद्भवस्यः सोमरघुलारेड्डिनामदेशः त्रिवेणीनामदेशः ज्योतिनामदेशः रेणुकानामदेशः सकलपस्यः मणिगोळगोत्रोद्भवस्यः पल्लेहनुमन्तरेड्डिनामदेशः वेंकटपनामदेशः सकलपस्यः परमगोळगोत्रोद्भवस्यः वारिनागिरिनामदेशः धनलक्ष्मीनामदेशः चिरञ्जीवभारतीनामदेशः प्रभाकरेड्डिनामदेशः भास्करेड्डिनामदेशः सकलपस्यः चनकेश्वर नारायणनामदेशः जयमनामदेशः सकलपस्यः सहगणपस्यः क्षेमः स्थैर्यः धैर्यः विजयः अभयः आयुः आरोग्यः ऐश्वर्य अभिवृद्धि सिद्ध्यर्थः धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थः वृत्ति विद्या व्यापार पाणिपंड वशसंपद व्यवसाय अभिवृद्धि सिद्ध्यर्थः धन धान्य समृद्ध्यर्थं धन कनक वस्तु वाहनादि अभिवृद्धि सिद्ध्यर्थः संपूर्णादि आरोग्य अनुग्रहार्थ सिद्ध्यर्थं श्री गंगा गौरी शंकर देवता अनुग्रहार्थ प्राप्त्यर्थः श्री गंगा गौरी शंकर देवता अनुग्रहार्थ अथ शुद्धोदक स्नान जलाभिषेक क्षीराभिषेकं समर्पयित्वा पूजाञ्च करिष्ये।